कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। ॐ नमो भगवते वासुदेवाय। श्रीमद्भागवते चतुर्थस्कन्धे अथ पञ्चविंशोऽध्यायः। मैत्रेय उवाच इति सन्दिश्य भगवान् वाहिषदैरभिपूजितः पश्यतां राजपुत्राणां तत्रैवान्तर्ददे हरः। रुद्रगीतं भगवतः स्तोत्रं सर्वे प्रचेतसः जपन्तस्ते तपस्ते वर्षाणाम् अयुतं जले प्राचीनवर्हिषं क्षत्रः कर्मस्वासक्तमानसं नारदोऽध्यात्मतत्त्वज्ञ कृपालु प्रत्यबोधयत् श्रेयस्त्वं कृतमद्राजन् कर्मणात्मन ईहसे दुःखहानिसुखावाप्ति श्रेयस्तन्नेह चेष्यते। राजोवाच न जानामि महाभाग परं कर्मापविद्धि ब्रूहि मे विमलं ज्ञानं येन मुच्येय कर्मभिः। ग्रहेषु कूटधर्मेषु पुत्रदारधनार्थदि न परं विन्दते मूढो भ्रामयन् संसारवर्त्मसु। नारद उवाच भो वो प्रजापते राजन् पशून् पश्य त्वयाध्वरे संज्ञापितान् जीवसंहान् निर्गणेन सहस्रश एते त्वां सम्प्रतीक्षन्ते स्मरन्तो वैशसं तव सम्परेतमयकूटै छिन्दन्त्युत्थितमन्यवः। अत्र ते कथयिष्येमुम् इतिहासं पुरातनं पुरञ्जनस्य चरितं निबोधगदतो मम। आसीत् पुरञ्जनो नाम राजा राजन् बृहच्छवा तस्या विज्ञातनामासीत् सखा विज्ञातचेष्टितः सोन्वेषमाण शरणं वभ्राम पृथिवीं प्रभु नानुरूप यदा विन्दत् अभूत् स विमना इव। न साधु मे नेता सर्वा भूतले यावती पुरः कामान् कामयमानोऽसौ तस्य तस्योपपत्तये। स एकदा हिमवतो दक्षिणेष्वथ सानुषु ददर्श नवविर्द्वार्भिः पुरं लक्षितलक्षणां प्राकारोपवनाट्टाल परिखैरक्षतोरणै स्वर्णरौप्यायशै शृङ्गै शङ्कुलां सर्वतो ग्रही नीलस्फटिकवैडूर्य मुक्तामरकतारुणै क्लप्तहम्यस्थलीं दीप्तां श्रिया भोगवतीमिव। सभाचत्वररथ्याभिराक्रीडायतनापणैः चैत्यध्वजपताकाभिर्युक्तां विद्रुमवेदिभिः पुर्यास्तु वायोपवने दिव्यद्रुमलताकुले नरद्विहङ्गालिकुलकोलाहलजलाशये। हिमनिर्झरविप्रुस्मत् कुसुमाकरवायुना चलत्प्रवालविटप नलिनीतटसम्पदि नानारण्यमृगव्रातै अनावाधे मुनिव्रतै आहूतं मन्यते पान्थो यत्र कोकिलकूजितै। यदृच्छया गतां तत्र ददर्श प्रमदोत्तमां भृत्यै दशभिरायान्तीम् एकैकशतनायकै पञ्चशीर्षाहिना गुप्तां प्रतिहारेण सर्वतः अन्वेषमाणां वृषभम् अप्रौढां कामरूपिणीं सुनाशां सुदतिं वालां सुकपोलां वराननां समविन्यस्तकर्णाभ्यां विव्रतिं कुण्डलश्रियं पिशङ्गनीविं शुश्रोणीं श्यामां कनकमेखलां पद्भ्यां कोणद्भ्यां चलतीं नूपुरैर्देवतामिव। स्तनौ व्यञ्जितकैशोरौ समवृत्तौ निरन्तरौ वस्त्रान्तेन निगूहन्तीं व्रीडया गजगामिनीं तामाह ललितं वीरः सव्रीडस्मितशोभनां
स्तंघेनापाङ्गपुङ्खेन स्पृष्टप्रेमोद्भ्रमद्भ्रुवा का त्वं कञ्जपलाशाक्षी कस्यासीह कुतः सती इमामुपपुरीं भीरु किं चिकीर्षसि शंसमे क एतेनुपथायेत एकादशमहाभटा एतावा ललना शुभ्रू कोऽयं ते हि पुरःसरः त्वं हीर्भवानश्यथवाग्रमापतिं विचिन्वति किं मुनिवद्रहो वने त्वदङ्घ्रिकामाप्तसमस्तकामं क्व पद्मकोशपतितकराग्रात् नाशां वरोर्वन्यतमां भुवस्पृक् पुरीमिमां वीरवरेण साकम् अर्हस्यलङ्कर्तुमदव्रकर्मणा लोकं परं श्रीरिव यज्ञपुंसा यदेशमापाङ्गविखण्डितेन्द्रियं सव्रीडभावस्मितविभ्रमद्भ्रुवा त्वयोपसृष्टो भगवान् मनोभव प्रवाधतेथानुग्रहाणशोभने त्वदाननं शुभ्रुसुतारलोचनं व्यालम्बनीलालकवृन्दसंवृतम् उन्नीय मे दर्शय वल्गुवाचकं यद्व्रीडया नाभिमुखं शुचिस्मिते नारद उवाच इत्थं पुरञ्जनं नारी याचमानम् अधीरवत् अव्यनन्दत तं वीरं हसन्ति वीरमोहिता न विदाम वयं सम्यक् कर्तारं पुरुषर्षभ आत्मनस्य परस्यापि गोत्रं नाम च यत्कृतम् इहाद्य सन्तमात्मानं विदाम न ततः परं येनेयं निर्मिता वीर पुरीशरणमात्मनः एते सखाय सख्यो मे नरा नार्यस्य मानद सुप्तायां मयि जागर्ति नागोऽयं पालयन् पुरीं दृष्टागतोऽसि भद्रं ते ग्राम्यान् कामान् अभीप्ससे उद्वहिष्यामि तांस्तेऽहं स्वबन्धुवीररिन्दम इमां त्वमधितिष्ठस्व पुरीं नवमुखीं विभो मयोपनीतान् गृह्णानः कामभोगान् सतं समा क्वं नु त्वदन्यं रमये यरतज्ञमकोविदम् असम्परायाभिमुखम् अस्वस्थनविदं पशुं धर्मो यथार्थकामौ च प्रजानन्दो मृतं यशः लोकाविशोका विरजा यान्न केवलिनो विदुः पितृदेवर्षिमृत्यानां भूतानामात्मनश्यः क्षेम्यं वदन्ति शरणं भवेस्मिन् यद्ग्रहाश्रमः का नाम वीरविख्यातं वदान्यं प्रियदर्शनं न व्रणीत प्रियं प्राप्तं माद्रशी त्वादृशं पतिं कस्यामनस्ते भुवि भोगि भोगयो स्त्रिया न सज्जेद्भुजयोर्महाभुज यो नाथवर्गाधिमलं गृणोद्यत स्मितावलोकेन चरत्यपोहितुं नारद उवाच इति तौ दम्पती तत्र समुद्य समयं मिथः तां प्रविश्य पुरीं राजन् मुमुदाते सतं समा उपगीयमानो ललितं तत्र च गायकै क्रीडन् परिवृतस्त्रीभिर्हृदि नीमाविशुचौ सप्तोपरिकृता द्वारः पुरस्तस्यातु द्वे अधः पृथक् विषयगत्यर्थं तस्यां य कञ्चनेश्वरः पश्य द्वारस्तु पौरस्त्या दक्षिणैका तथोत्तरा पश्चिमे द्वे अमूषां ते नामानि नपवर्णये खद्योता विमुखिर्च प्राक् द्वारावेकत्र निर्मिते बिभ्राजितं जनपदं याति ताभ्यां धुमत्सकः नलिनी नालिनी च प्राक् द्वारावेकत्र निर्मिते अवधूतसकस्ताभ्यां विषयं याति सौरभम् मुख्यानां परस्ताद्वात् तया पणवहूदनौ विषयौ याति पुरराट् रसज्ञविपणान्वितः पितृहुर्नपपुर्याद्वार दक्षिणेन पुरञ्जनः राष्ट्रं दक्षिणपञ्चालं याति श्रुतधरान्वितः देवहुर्नाम पुर्याद्वा उत्तरेण पुरञ्जनः
राष्ट्रमुत्तरपञ्चालं याति श्रुतधरान्वितः आसुरीनां पश्चाद्वास्तया याति पुरञ्जयः ग्रामकं नाम विषयं दुर्मदेन समन्वितः निरतीनां पश्चाद्वास्तया याति पुरञ्जनः वैशसं नाम विषयं लुब्धकेन समन्वितः अन्धावमीशां पौराणां निर्वाक्पेशस्कृतावुभौ अक्षण्वताम् अधिपतिस्ताभ्यां याति करोति च सयर्हन्तपुरगतो विसूचीन समन्वितः मोहं प्रसादं हर्षं वा याति जायात्मजोद्भवम् एवं कर्मसु संसक्तः कामात्मा वञ्चितो बुधः महिषी यद्यदीहेत तत्तदेवान्ववर्तत क्वचित् पिबन्त्यां पिबति मदिरां मदविह्वलः अश्नन्त्यां क्वचिदश्नाति जक्षत्यां सह जक्षति क्वचित् गायति गायन्त्यां रुदत्यां रुदति क्वचित् हसन्त्यां हसति जल्पन्त्यामनुजल्पति क्वचित् धावति धावन्त्यां तिष्ठन्त्यामनुतिष्ठति अनुसेते शयानायाम् अन्वास्ते क्वचिदाशतिं क्वचित् शृणोति शृण्वन्तां पश्यन्तामनुपश्यति क्वचित् जिघ्रति जिघ्रन्त्यां स्पृशन्त्यां स्पृशति क्वचिच्च शोचतीं जायाम् अनुशोचति दीनवत् अनुहृषति हृष्यन्त्यां मुदितामनुमोदते विप्रलब्धो महिष्यैवं सर्वप्रकृतिवञ्चितः नेच्छन्न अनुकरोत्यज्ञः क्लैव्यात् क्रीडामृगो यथा। जय जय स्वस्ति। श्रीमद्भागवते महापुराणे पारमहंस्या सहितायां चतुर्थे स्कन्धे पुरञ्जनोपाख्याने पञ्चविंशोऽध्यायः। श्रीबालकृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। श्रीगोविन्दाय नमो नमः।